ॐ श्रीगुरुभ्यो नमः। शुक्लाम्भरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। श्रीगुरुभ्यो नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भावति वद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यञ्जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद्यतच्छादितपरसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारम् लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिश्शङ्कलीलानिलयनममृतसन्धसन्दोहमन्तः सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ
कष्टाते सृष्टिचेष्टा बहुतर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेज्जीवाः कथौ वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरस सुधाम्भोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरन्यभ्यर्थितानप्यर्थान् कामानजस्रम् वितरति परमानन्दसान्द्राङ्गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वम् क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यादिश्यतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत्यतुल गुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनिमनं विश्वतेजोहराणाम् तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसिन क्वापि ते सङ्गवार्ता तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्फर्दिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमार्जहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौवनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कितः श्रीमद्बाहु चतुष्कसङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरान्तकं वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयादचापलबलाच्चापल्य वार्तोदभूत्
लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेत् यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्ताव दत्तादरा। एवं भूतमनोज्ञता नवसुधा निस्यन्दसन्दोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम्। सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतभास्पविसरैरानन्दमूर्च्छोद्भवैः। एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयादृक्षोत्तरमतरो योगीश्वरैर्गीयते। सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ। निष्कामन्नियतस्वधर्मचरणं यत्कर्मयोगाभिदं तद्दूरेत्यफलैयदौपनिषदज्ञानोपलभ्यं पुनः। तत्त्वौ त्वद्व्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी। अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथेऽथवाप्युचतता मायान्ति किन्तावता। क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्य मन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः। त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेश तस्तन्वती। सद्यः सिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदः प्रेम प्रौढिरसार्द्रता धृततरं वातालयाधीश्वर। इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ तृतीयं दशकं भक्तस्वरूपवर्णनम्। पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुम् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान्। गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयाम्। भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं गायं कुहचन विपत्स्यामि विजने। कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती।
न के लोकेऽस्मिन्न निशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मकगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भातितपरचित् सदानन्दाद्वैत प्रसरपरिमग्ना किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन्न खलु हृदिसन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचो वचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरात्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसम् भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमन् पीडापरिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभिस्तव हि करुणायावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं नाम तृतीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम् दृढतादिभिर्यमैराप्लवादि नियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः
तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्महे भवदु पासनोन्मुखाः अस्फुटे वपुषि ते प्रयत्नतः धारयेमधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताहृतात्मनाम् सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युता वारभेमहि च धारणाधिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्य च सुषुम्नयासनैः लिङ्गदेहमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्ष्कपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोन्ष्मनार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य च क्षितिपयो महो निलब्ध्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयानुच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायाङ्गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून्नान्होन्नरात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परानन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवहा विश्वं च कार्यविभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम्
नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः। एवं च द्विपरार्थकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयम् मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तास्य सा स्याः सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयम् माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधत् निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवेत् प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामविसावितिर्भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्क पाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधित् श्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्य वृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योमततः ससर्जिथ विभो स्पर्शन्ततो मारुतम् तस्माद्रूपमतो महोऽथ च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाता पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डौ व्यथाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत् सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैकरपातमूर्धनिवहैर्निःशेष जीवात्मकः निर्भातोऽसि मरुत्पुराधिपन् समां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तम्।
नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयतान् गतस्य पातालमीश तव पादतलौ वदन्ति। पादोर्ध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन्। जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे। क्षोणीतलं जघनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणे। ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम्। एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते। त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः। उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे। निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलन् तव नासिके द्वे। लोभत्रपे च भगवन्नद्धरोत्तरोष्ठौ तारागणाश्च दशनाश्च मनश्च दंष्ट्रा। मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः। सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्म देवः। पृष्ठं त्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष। कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजाप्रतिरसौ वृषणौ च मित्रः। श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्तुष्ट्रसैन्धवमुखा गमनन्तु कालः। विप्रादिवर्णभवनौ वदनाब्जबाहू चारूरुयुग्मचरणन् करुणां बुधे ते। संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः। नाड्यः सरित्समुदयस्तरवश्च रोमा जीयादिवौ वपुरनिर्वचनीयमीश। ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः। तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान्। इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च। एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं। यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्य जीवात्मकम् यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः।
सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत्त्वं जगतां पतेतपतपेत्येवं हि वैहायसीं वाणीमेनमशिश्रवः श्रुतिसुखां कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रसमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदातत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुकाल्लक्ष्मीः स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवं तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदीप्राकृति श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तव रूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुची चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसितत् स्यन्दप्रसन्नाननम् राजत्कम्बुगदारिपङ्कजधर श्रीमद्भुज मण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमल भूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवत्स्वरूप परमिथ्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष्य नितरां तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयः स भगवन् योल्लाघताम्
इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम्। सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम्। अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात्। प्राग्ब्रह्मकल्पजनुषां च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। पञ्चाशदब्दमधुना स्ववयोऽर्थरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ। तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासन्। दिनावसानेऽथ सरोजयोनिः सुषुप्तुकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम्। तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा। कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना। चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम्। ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्। तरेततम्भोरुहकुड्मलन्ते कलेवरात्तोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरब्धिः स्वधाभिद्वान्तमलन्यकृन्तत्। सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः। अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालयवास विष्णो। इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम्।
नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम्। स्थितः स कमलोद्भवः नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्तानः चतुर्वदनतामगाद्विकसद्दष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलम् विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् त एष कमलोदरे महति निस्सहायो ह्यहम् कुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं तु कलेवरं दृष्टवान् ततः सकलनालिका विवर्र मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिशन्न एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत्प्रबोध विशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्ट परितुष्टधीर्भुजगभोग भागाश्रयम् किरीटमकुटोल्लसत्कटक हारकेयूरयुङ्मणिस्फुरतमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभङ्गलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णितः स्वगुणबं हि मा पाहि माम् लभस्व भुवनत्रयीरचन दक्षतामक्षताम् गृहानमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरच्युत्कटेत्युदीर्य गिरमाधदा मुदितचेतसौ वेधसम् शतकृततपास्ततः स खलु दिव्यसंवत्सरानवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किं कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपाथसीपीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्री दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात्
अम्भोजयोनिरससृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चाम् जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधान् स सृष्ट्वा उत्तामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दम् भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोद किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घः सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्तमञ्च वाणी विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराण निवहानपि सर्वविद्याः कुर्वन्निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभर्जन्म नु तद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षोन्भवनौ विविक्षोन् ध्वास्तौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमापकोपः
सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रसप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्षः खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिः स्तुवतो मुनीन्द्राः अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवस्त्रिभिर्माम् उपेतमित्यात्तकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकम् वृषान्यरुन्धान्निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयंस्त्वां भक्तैकदृशः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजासृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैयतोऽस्य नासापुटात् समभवशिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समद्रुम्भथास्त्वम् अब्रे तथाविधमुदीक्ष्य भवन्तमुच्यैः विस्मेरतां विधिरगात् सह सूनुभिः स्वैः कोसावचिन्त्य महिमा कितिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगज्जिथ घोरघोरम्
तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः शयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वः प्रसारि परिधूम्रविधूतरोमा प्रोदीप्तवालधिरवाङ्मुखघोरगोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलन्तदनुसङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिल्लकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधा मदधाः सलीलम् अभ्युद्धरन्नथ च थरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिक पीवरात्मा उद्धूतघोरसलिलाज्जलद्धेरुचन्दन् क्रीडावराहवपुरीश्वर पाहि रोगात्। इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं च 12 दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ 13 दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षं त्वावद्वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमतीं प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिन दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन्दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नगतगरः नियुद्धेन क्रीडन् घटघटरवोत्कृष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे धृतममुम् निरुन्ध्यां सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघातौद्भूमौ झटिति पतितायाम हह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमर्षि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात्
समारुष्टो मुष्ट्या स खलु वितुदं स्त्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपथदृशिभिः श्लाघितहतिः तदा त्वामुत्थामप्रमदभरो विद्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि पातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम 13 दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ 14 दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुश्चतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजा यथा जनानां
प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्याननं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता पन्थकृत्येष्वसक्ता त्वमृतकृतुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयम् यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजन तत्त्वाल्लोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरूपात्तैरासनाद्यैर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्कम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहः बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजिद्रितो बाललाली विशति हि गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्धोपगामी मयि निहितमकामं कर्म तु दक्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढत्वं तद्विधूयाम यान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशः नाम पञ्चदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।